स्वागतं शुभस्वागतं सर्वेभ्यः छात्रेभ्यः। सरस्वती नृत्यतु मेति वाचि मे सदा। नाम कक्षायाः अन्तिमः पाठः पर्यावरणम् इति पाठं पठन्तः स्मः। प्रस्तुतो वयं पाठ्यांशः पर्यावरणविषयकः लघुनिबन्धोऽस्ति। अत्याधुनिकजीवनशैल्यां प्रदूषणं प्राणिनां पुरतः अभिशापरूपेण समायातं। नदीनां वारि मलिनं सञ्जातं। शनैः शनैः धरा निर्वनं जायमाना अस्ति। यन्त्रेभ्यो निस्सारितवायुना वातावरणं विषाक्तं रुजाकारकञ्च भवति। वृक्षाभावात् प्रदूषणकारणाच्च बहूनां पशुपक्षिणां जीवनमेव सङ्कटापन्नं दृश्यते। वनस्पतीनाम् अभावदशायां न केवलं वन्यप्राणिनाम् अपितु अस्माकं समेषाम् एव जीवनं स्थातुं नैव शक्यते। पादपाः अस्मभ्यं न केवलं शुद्धवायुमेव यच्छन्ति, अपितु ते अस्माकं कृते जीवने उपयोगाय पत्राणि, पुष्पाणि, फलानि, काष्ठानि, औषधीन्, छायाञ्च वितरन्ति। अस्मात् हेतोः अस्माकं कर्तव्यम् अस्ति यत् वयं वृक्षारोपणं, तेषां संरक्षणं, जलशुचिताकरणम्, ऊर्जायाः संरक्षणम्, उद्यानतडागादीनां शुचितापूर्वकं पर्यावरणसंरक्षणार्थं प्रयत्नं कुर्याम। अनेनैव अस्माकं सर्वेषां जीवनम् अनामयं सुखावहञ्च भविष्यति। प्रकृतिः समेषां प्राणिनां संरक्षणाय यतते। इयं सर्वान् पुष्णाति, विविधैः प्रकारैः सुखसाधनैश्च तर्पयति। पृथिवी, जलं, तेजः, वायुः, आकाशः च अस्याः प्रमुखानि तत्त्वानि। तान्येव मिलित्वा पृथक्तया वा अस्माकं पर्यावरणं रचयन्ति। आव्रियते परितः समन्तात् लोकः अनेन इति पर्यावरणं। यथा अजातशिशुः मातृगर्भे सुरक्षितः तिष्ठति, तथैव मानवः पर्यावरणकुक्षौ। परिष्कृतं प्रदूषणरहितञ्च पर्यावरणम् अस्मभ्यं सांसारिकं जीवनसुखं, सद्विचारं, सत्यसङ्कल्पं, माङ्गलिकसामग्रीञ्च प्रददति। प्रकृतिकोपैः आतङ्कितो जनः किं कर्तुं प्रभवति? जलप्लावनैः, अग्निभयैः, भूकम्पैः, वात्याचक्रैः, उल्कापातादिभिश्च सन्तप्तस्य मानवस्य क्व मङ्गलम्? अत एव अस्माभिः प्रकृतिः रक्षणीया, तेन च पर्यावरणं रक्षितं भविष्यति। प्राचीनकाले लोकमङ्गलाशंसिनः ऋषयो वने निवसन्ति स्म। यतो हि वने सुरक्षितं पर्यावरणम् उपलभ्यते स्म। तत्र विविधाः विहगाः कलकूजि श्रोत्ररसायनं ददति। सरितो गिरिनिर्झराश्च अमृतस्वादु निर्मलं जलं प्रयच्छन्ति। वृक्षाः लताश्च फलानि, पुष्पाणि, इन्धनकाष्ठानि च बाहुल्येन समुपहरन्ति। शीतलमन्दसुगन्धवनपवनाः औषधकल्पं प्राणवायुं वितरन्ति। परन्तु स्वार्थान्धो मानवः तदेव पर्यावरणम् अद्य नाशयति। स्वल्पलाभाय जनाः बहुमूल्यानि वस्तूनि नाशयन्ति। जनाः यन्त्रागाराणां विषाक्तं जलं नद्यां निपातयन्ति। तेन मत्स्यादीनां जलचराणां च क्षणेनैव नाशो भवति। नदी जलमपि तत् सर्वथा अपेयं जायते। मानवाः व्यापारवर्धनाय वनवृक्षान् निर्विवेकं छिन्दन्ति। तस्मात् अवृष्टिः प्रवर्धते। वनपशवश्च शरणरहिताः ग्रामेषु उपद्रवं विदधति। शुद्धवायुरपि वृक्षकर्तना सङ्कटापन्नो जायते।
एवं हि स्वार्थान्धमानवैः विकृतिम् उपगता प्रकृतिः एव सर्वेषां विनाशकर्त्री भवति। विकृतिमुपगते पर्यावरणे विविधाः रोगाः भीषणसमस्याश्च सम्भवन्ति। तत्सर्वम् इदानीं चिन्तनीयं प्रतिभाति। धर्मो रक्षति रक्षितः इत्यार्षवचनं। पर्यावरणरक्षणमपि धर्मस्यैव अङ्गमिति ऋषयः प्रतिपादितवन्तः। अत एव वापि कूपतडागादिनिर्माणं देवायतन विश्रामगृहादिस्थापनञ्च धर्मसिद्धेः स्रोतोरूपेण अङ्गीकृतम्। कुक्कुर सूकर सर्प नकुलादिस्थलचराः मत्स्य कच्छप मकरप्रभृतयः जलचराश्च अपि रक्षणीयाः। यतः ते स्थलमलानाम् अपनोदिनः जलमलानाम् अपहारिणश्च। प्रकृतिरक्षया एव लोकरक्षा सम्भवति इत्यत्र नास्ति संशयः। अद्य एतस्य पाठस्य अभ्यासं सम्पादयामः। Today we will discuss about the exercises of this lesson. This is a beautiful picture, so you have to practice picture writing also. You can see this picture and can write some 5 to 10 sentences. Astu abhyasah ekapadena uttaram likata. You have to answer in one word. मानवः कुत्र सुरक्षितः तिष्ठति? Where man is safe? Where? जानन्ति? मानवः कुत्र सुरक्षितः तिष्ठति? उत्तरं पर्यावरणकुक्षौ. उत्तरं पर्यावरणकुक्षौ. सुरक्षितं पर्यावरणं कुत्र उपलभ्यते स्म? सुरक्षितं पर्यावरणं कुत्र उपलभ्यते स्म? Where neat and clean unpolluted environment was available? उत्तरं वने. सुरक्षितं पर्यावरणं कुत्र उपलभ्यते स्म? वने. अनन्तरं पश्यामः। तृतीयः प्रश्नः, आर्षवचनं किमस्ति? आर्षवचनं किमस्ति? धर्मो रक्षति रक्षितः. धर्मो रक्षति रक्षितः. आर्षवचनं किं? धर्मो रक्षति रक्षितः इति. पर्यावरणमपि कस्य अङ्गमिति ऋषयः प्रतिपादितवन्तः. So rishis told that protecting the environment is part of what? उत्तरं पर्यावरणमपि कस्य अङ्गमिति ऋषयः प्रतिपादितवन्तः. उत्तरं धर्मस्य. उत्तरं धर्मस्य. लोकरक्षा कया सम्भवति? Protecting the world is possible by what? लोकरक्षा कया सम्भवति? लोकस्य रक्षा लोकरक्षा. अवगतं? कया, by what you can? उत्तरं पर्यावरणरक्षया. उत्तरं पर्यावरणरक्षया. षष्ठः प्रश्नः, अजातशिशुः कुत्र सुरक्षितः तिष्ठति? Unborn child is safe where? Where do you find unborn child is safe? उत्तरं मातृगर्भे. मदर्स वूम्ब. मातृगर्भे इति उत्तरम्. अन्तिमः प्रश्नः, प्रकृतिः केषां संरक्षणाय यतते? प्रकृतिः केषां संरक्षणाय यतते? Always nature tries to protect whom? उत्तरं समेषां प्राणिनाम् अथवा प्राणिनाम् इति लिखितुम् अर्हन्ति.
प्रकृतिः केषां संरक्षणाय यतते समेषाम् इति। पुनरेकवारं सर्वेषां प्रश्नानाम् उत्तराणि पश्यामः। प्रथमः अभ्यासः, एकपदेन उत्तरं लिखतु। मानवः कुत्र सुरक्षितः तिष्ठति? उत्तरं पर्यावरणकुक्षौ। द्वितीयः प्रश्नः, सुरक्षितं पर्यावरणं कुत्र उपलभ्यते? उत्तरं वने। तृतीयः प्रश्नः, आर्षवचनं किम्? आर्षवचनं किम्? If you want to see, I will show you. See here. धर्मो रक्षति रक्षितः इत्यार्षवचनम्। अत्र यण्सन्धिः इति अधिकम् आर्षवचनम् इत्यार्षवचनम्। अवगतम्? आर्षवचनं किं? धर्मो रक्षति रक्षितः। दिस् इस् सेम्। पर्यावरणमपि कस्य अङ्गमिति ऋषयः प्रतिपादयन्ति? उत्तरं धर्मस्य। उत्तरं किमस्ति? धर्मस्य। लोकरक्षा कया सम्भवति? लोकरक्षा कया सम्भवति? You want to see? I will show you the answer. लोकरक्षा कया सम्भवति? प्रकृतिरक्षया एव लोकरक्षा सम्भवति. So what is the answer? प्रकृतिरक्षया, पर्यावरणरक्षया इति उत्तरम्। लोकरक्षा कया सम्भवति? प्रकृतिरक्षया, पर्यावरणरक्षया। अजातशिशुः कुत्र सुरक्षितः तिष्ठति? अजातशिशुः कुत्र सुरक्षितः तिष्ठति? अजातशिशुः कुत्र सुरक्षितः तिष्ठति? पश्यन्तु, अजातशिशुः मातृगर्भे सुरक्षितः तिष्ठति। अनन्तरं पर्यावरणकुक्षौ इत्यस्य अपि कस्यचित् उत्तरम् आसीत्। प्रकृतिः केषां संरक्षणाय यतते? प्रकृतिः केषां संरक्षणाय यतते? प्रकृतिः समेषां प्राणिनां संरक्षणाय यतते। प्राणिनां, समेषां प्राणिनां। I hope you got the correct answers. सर्वेपि सर्वेषाम् उत्तरं प्राप्तवन्तः। मानवः कुत्र सुरक्षितः तिष्ठति? पर्यावरणकुक्षौ। सुरक्षितं पर्यावरणं कुत्र उपलभ्यते? वने। आर्षवचनं किमस्ति? धर्मो रक्षति रक्षितः। पर्यावरणम् अपि कस्य अङ्गमिति ऋषयः प्रतिपादयन्ति? धर्मस्य। लोकरक्षा कया सम्भवति? प्रकृतिरक्षया। अजातशिशुः कुत्र सुरक्षितः तिष्ठति? मातृगर्भे। प्रकृतिः केषां संरक्षणाय यतते? प्रकृतिः समेषां प्राणिनाम्। अग्रिमाभ्यासम् अनन्तरकक्षायां पश्यामः। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादः।